होरात्रे पार्श्वे नक्षत्राणि रूपमिष्णो व्यातम् कृष्णन्निखाणामयिखाणा ॐ इदम् अग्ने नमः स्वाहा ॐ मा भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्ट्वागुस्तनो निर्वशेमहि देवैतं जगायुः शतमिन्नु जरदो अन्तिदेवाजुषानश्चग्राजरसन्तनूनाम् ॐ मा पुत्रासो यत्र भवन्ति मानो मर्यादे रिकतायुर्गन्तोः अधिकृत्योरधिरन्त्रमाता सविता सपुत्राः विश्वे देवा अदितिः पञ्चजना अधिकृजात्मसर्जनित्वम्मा देवः शान्तिरन्तरिक्षपुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः सामा शान्तिरेधि। अब ये लास्ट तेरा है, इसमें सभी को आपको ओम मायतावानस्य महिमातो जायास्य पूर्वकः आदो विश्वात् भूतानि त्रिपादस्यामृतं दिवि सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो वेन्नः पशुभ्यः। ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मंगलम् येषां हरिहस्तो भगवान् मंगलाय तनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव ॐ विद्याबलं देवबलं तदेव ॐ लक्ष्मीपते ते गृहं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां त्रार्यः येषामिन्दिवृक्ष्यामो हरिहस्तो जनार्दनाः। वन्दे काशीं गुहां